नारायण द्वादशादित्या रुद्रावसः सर्वाणि सन्नांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्ऋग्वेदशिरोधीये ओम अदनित्यो नारायणः ब्रह्मा नारायणः सहस्र नारायणः चक्रस्थ नारायणः विशालस्थ नारायणः ईशस्थ नारायणः ईशस्थ नारायणः ऊर्ध्वस्थ नारायणः अधस्थ नारायणः अन्तर्बहिस्थ नारायणः नारायण एवेदं सर्वं जगभूतं यच्चराव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धदेवो एको नारायणो द्वितीयोऽस्ति कश्चित् य एवं वेदः स विष्णुरेव भवति एतद्वेदशिरोयोगीये ओम इत्यद्रेव्याहरे नमः इति पश्चात् नारायणाय इति परिषात् ओम इत्येकाक्षरं नमः इति द्वयक्षरे नारायणाय इति एकाक्षराणि एतद्वै नारायणस्याक्षरपदं यो वै नारायणस्याक्षरपदमन्येति अनपबृह सर्वमायुधेति विन्दते पादापत्यं रायस्पोषं गौपत्यं ततो मृतत्वमस्ते एतत्सामवेदशिरोधीये ओम प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपं अकार उकार मकार इति अनेकदा संभवर्तते तदोमिति यमुक्तं च ते योगी गमसंसारमुनिराट् ओम नमो नारायणाय इति मन्त्रो उपासको वैकुण्ठवनं गमिष्यति तदिदं पुण्डरीकं विज्ञानघनं तस्मत्तदेवावमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनः ब्रह्मण्यो पुण्डरीकाक्ष ब्रह्मण्यो विष्णुरक्षित सर्वभूतस्थमेकं वै नारायण कारणं पुरुषम् अकारणं परं ब्रह्म एतदथर्ववेदशिरोधीते ओम रात्रिकृतं पापनाशति सायं दिवसकृतं पापनाशति सायं रात्रव्यान पाप भवति पंचमहापातकोपपातके प्रविच्यते सर्ववेदकारण पुण्यं लभते नारायणसायुज्यमवाप्नोति श्रीमन्नारायणसायुज्यमवाप्नोति एवं वेदः न भवतु तनो भुनक्तु सवेङ्करवावै तेजस्विनावधीतमस्तु महाविद्विषावहै ओम शान्ति दक्षिणं कुञ्जयित्वा नागभोगे कछड़ी आना वंदन कछड़ी श्री वैकुंठनाथ भगवान को Etik.